नमस्ते समृद्धं संस्कृतं प्रति स्वागतं संस्कृत सप्ताहस्य विशेष कार्यक्रमे अस्मिन् अद्य बालनिकुञ्जं भवति तदर्थं अस्माभिः सह संस्कृतभाषिणः बालकाः सन्ति बालकानां क्रीडया वृद्धाः अपि बालायन्ते खलु पुनः युवकानां किशोराणां च कार्यं वक्तव्यं नास्ति किल किञ्चित् कालं यावत् वयमपि बालत्वं प्राप्य आनन्दम् अनुभवामः नमस्ते नमस्ते एकः सुन्दरः चतस्रः सुन्दर्यः च सन्ति किल किं कुर्वन्ति भवन्तः भगिनीं प्रतीक्षमाणाः एवं वा एवं तर्हि परिचयं कुर्मः आम् कः प्रथमं करोति आं करोमि अहं करोमि नाम समन्विता केन्द्रविद्यालयपट्टमध्ये पठामि मम गृहे माता पिता अग्रजा मातामही अपि सन्ति मम गृहम् उल्लूर् ग्रामे अस्ति मम गृहस्य समीपे सर्वं बहूनि बालकाः मया सह क्रीडितुं सन्ति कस्यां कक्षायां पठति अहं पञ्चमे कक्षायां पठामि चतुस्रणां बालिकानां मध्ये एकः सुन्दरः उपविशति भवानेव वदतु मम नाम केशवान्तः अहं वट्टूर्काव ग्रामे आगच्छति मम गृहे माता पिता मम अनुजः सन्ति मम विद्यालयस्य नाम केन्द्रविद्यालयः मम नाम श्रीलक्ष्मी अहम् अरेङ्गावतः आगच्छामि सेण्ट् फ्रान्सिस् यू पी स्कूल् आम्बल्लूर् विद्यालये चतुर्थ्यां कक्षायां पठामि श्रीलक्ष्म्याः ज्येष्ठा अपि अत्र उपविशति वा मम नाम श्रीदेवी अहं सप्तम्यां कक्षायां पठामि सेण्ट् फ्रान्सिस् यू पी स्कूल् आम्बलूर् नाम विद्यालये पठामि एर्णाकुळं जिल्ला एर्णाकुळं जनपदे अरेङ्गाव् देशात् आगच्छामि मम गृहे माता पिता पितामही अनुजा अपि सन्ति एका सुन्दरी अपि अवशिष्टा अस्ति खलु मम नाम सरस्वती अहं मुवाटुपुरायां वसामि अहं निर्मला पब्लिक् विद्यालये नवम्यां कक्षायां पठामि मम गृहे माता पिता अनुजः च सन्ति एकां क्रीडां क्रीडामः वा आम् क्रीडायाः काचित् विशेषता अस्ति वदामि विजयी भवति चेत् तस्य कृते उपहारः अस्ति अत्र तु उपहारः वस्तु नास्ति उपहारसमर्पणं भवन्तः एव कुर्वन्ति कथमित्युक्ते समनितायाः विजयः भवति चेत् उपहारसमर्पणं यः इच्छति सः तस्य अभिरुच्यनुसारं गीतालापनं वा कथाकथनं वा इत्यादि किमपि कुर्वन्तु सिद्धाः वा प्रथमं केशवानन्दस्य समीपम् एका प्रहेलिका धावति तुरकः कूर्दति तुरकः तोयं दृष्ट्वा स्थगति च तुरकः उत्तरं किम् अहं जानामि वदतु पादरक्षा हा समीचीनं का उपहारं ददाति अहं दास्य किं करोति गीतालापनं करोमि करोतु सुरस सुबोधा विश्वमनोज्ञा ललिता हृद्यारमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कवि कोकिल वाल्मीकि विरचित रामायण रमणीय कथा अतीव सरला मधुरा मंजुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना व्यास विरचिता गणेश लिखिता महाभारते पुण्य कथा कौरव पांडव शंकर मथिता नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना स्वागत श्रीलक्ष्मी सिद्धा वा पृच्छामि वा वृषभ शेदे रज्जुर् धावति कूष्माण्डः तमाम का उपहारं ददाति अहं ददामि अहं ददामि किं करोति एक अभिनयं गीतं भवतु एकः शृगालः
एकः शृगालः वनं गच्छति सः वनं गच्छति एकः शृगालः एकः शृगालः वनं गच्छति सः वनं गच्छति पिपासा तस्य बुभुक्षा पिपासया बुभुक्षया वनं गच्छति सः वनं गच्छति किं च करोति सः किं च करोति किं च करोति सः किं च करोति तत्र गच्छति किमपि न लभते तत्र गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते श्रान्तः जायते श्रमः जायते तस्य श्रान्तः जायते श्रमः जायते किं च करोति सः किं च करोति किं च करोति सः किं च करोति पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् श्रान्तः जायते खिन्नः जायते किं च करोति सः किं च करोति किं च करोति सः किं च करोति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति श्रान्तः जायते खिन्नः जायते सः श्रान्तः जायते खिन्नः जायते किं च वदति सः किं कथयति किं कथयति सः किं कथयति आम्लं द्राक्षाफलं तत् आम्रं द्राक्षाफलम् इत्येवं कथयति सः पलायति कथमस्ति गीतम् धन्यवादः अग्रिमम् अहं पृच्छामि कस्य कृते श्रीदेव्याः आं करोतु एकं वस्तु तस्य शिरः नास्ति हस्तौ स्तः अङ्गुल्यः न सन्ति पादौ न स्तः किन्तु दूरं चलति वदतु सामान्यं सर्वे अपि उपयोगं कुर्वन्ति युतकं किल आम् कः उपहारः ददाति अहमेकं सुभाषितं वदामि अयं निजपरो वेदी गणनालगुचेदसा उदारचरितानां तु वसुदेव कुटुम्बकम् अग्रिममहं पृच्छामि अस्तु नरः नास्ति खगः नास्ति नेत्रयोः मित्रं नेत्रः अस्ति पादावि अस्ति कः अहं जानामि उपनेत्रम् आम् श्रीलक्ष्मी उपहारं ददाति किल आम् किं करोति शिशुगीतं गायामि गायतु बालशुनक बालशुनक किं करोति रे बालशुनक बालशुनक किं करोति रे बालशुनक किं करोति चोर आगते बालशुनक किं करोति चोर आगते भौ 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 भषामि चोर आगते भौ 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 भषामि चोर आगते तस्य पादं गृह्णामि चोर आगते तस्य पादं गृह्णामि चोर आगते बालशुनक बालशुनक किं करोति रे बालशुनक बालशुनक किं करोति रे सिंहशिशोरागमने किं करोति रे सिंहशिशोरागमने किं करोति रे धावामि धावामि शीघ्रं प्रभो धावामि धावामि शीघ्रं प्रभो धावित्वा आत्मानं रक्षयामि भो धावित्वा आत्मानं रक्षयामि भो
उत्तमम् अस्ति। समनिदाय समयं पृच्छामि वा? आम्। वृक्षाग्रे वासं करोति। पक्षी नास्ति। नेत्रत्रयम् अस्ति। शिवः नास्ति। जलं धरति किन्तु मेघः नास्ति। सः कः? किं स्यात्? नारिकेलं वा? अस्तु, उत्तमम्। श्रीदेवी उपहारं ददाति वा? किं करोति? अहमेकां कथां कथयामि। वदतु। मम कथायाः नाम बुद्धिमान् शिष्यः। काशीनगरे एकः पण्डितः वसति स्म। तत्र एकः शिष्यः आगच्छत्। सः अवदत्, प्रभो अहं विद्याभ्यासम् इच्छामि, अतः मां पाठयतु इति। अतः गुरुः तस्य बुद्धिपरीक्षार्थम् एकं प्रश्नं पृष्टवान्। देवः कुत्र वसति? अतः शिष्यः उक्तवान्, देवः कुत्र न वसति? कृपया भवानेव उत्तरं वदतु इति। अतः सन्तुष्टः गुरुः उक्तवान्, देवः सर्वत्र अस्ति, सः सर्वव्यापी अस्ति, भवान् बुद्धिबलः अस्ति, अतः भवान् अत्रैव स्थित्वा पठनं करोतु इति। उत्तमकथा। सरस्वती एकं काव्यालापनं करोति वा? अहं कुमारसम्भवस्य पञ्चमसर्गात् उद्धृतानि कतिपयश्लोकानि आलपामि। तथा समक्षं दहता मनोभवं पिनाकिना भग्नमनोरथा सती निनिन्दरूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता येष सा कर्तुमवन्ध्यरूपतां समाधिमास्थाय तपोभिरात्मनः अवाप्यते वा कथमन्यथा द्वयं तथाविधं प्रेमपतिश्च तादृशः। कथमासीत् कव्यालापनम्? मिलित्वा एकं ध्येयमन्त्रं वदामः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। समृद्धं संस्कृतस्य अद्यतनवैभवम् अत्र सम्पद्यते। सर्वेभ्यः शुभं भूयात्।